सप्तदशः सर्गः वानरसृष्टिः पुत्रत्वन्तु गते विष्णौ राज्ञस्तस्य महात्मनः उवाच देवताः सर्वाः स्वयंभूर्भगवानिदं सत्यसन्धस्य वीरस्य सर्वेषान्नो हितैषिणाः विष्णोः सहायान् बलिनस्सृज्यध्वं कामरूपिणः मायाविदश्च शूरांश्च वायुवेगसमाञ्जवे नयज्ञान् बुद्धिसम्पन्नान् विष्णुतुल्यपराक्रमान् असंहार्यानुपायज्ञान् सिंहसंहननान्वितान् सर्वास्त्रगुणसम्पन्नानामृतप्राशनानिव अप्सरस्सु च मुख्यासो गन्धर्वीणां तनूषु च किन्नरीणां च गात्रेषु वानरीणां तनूषु च यक्षपन्नगकन्यासु ऋक्षिविद्याधरेषु च सृजध्वं हरिरूपेण पुत्रांस्तुल्यपराक्रमान् पूर्वमेव मया सृष्टो जाम्बवान् ऋक्षपुङ्गवः जृम्भमाणस्य सहसा मम वक्त्रादयाजत ते तथोक्ता भगवता तत् प्रतिश्रुत्य शासनं जनयामासुरेवन्ते पुत्रान् वानररूपिणः ऋषयश्च महात्मानः सिद्धविद्याधरोरगाः चारणाश्च सुदान्वीरान् ससृजुर्वनचारिणः वानरेन्द्रं महेन्द्राभमिन्द्रो वालिनमूर्जितं सुग्रीवं जनयामास तापनस्तपतां वरः बृहस्पतिस्त्वजनयत्तारन्नाम महाहरिं सर्ववानरमुख्यानां बुद्धिमन्तमनुत्तमं धनस्य सुतश्रीमान् वानरो गन्धमादनः विश्वकर्मा त्वजनयन्नलन्नाम महाहरिं पावकस्य सुतश्रीमान् नीलोऽग्निसदृशप्रभुः तेजसा यशसा वीर्यादत्यरिच्यत वानरान् रूपद्रविणसम्पन्नान् अश्विनौ रूपसम्मतौ मैन्दं च द्विविधञ्चैव जनयामास तु स्वयं वरुणो जनयामास सुषेणन्नाम वानरं शरभं जनयामास पर्जन्यस्तु महाबलं मारुतस्यात्मज श्रीमान् हनुमान्नाम वानरः वज्रसंहरणोपेतो वैनतेयसमोजवे सर्ववानरमुख्येषु बुद्धिमान् बलवानपि ते सृष्टा बहुसाहस्रादशग्रीववधे रताः अप्रमेयबलावीरा विक्रान्ताः कामरूपिणः मेरुमन्दरसङ्काशा वपुष्मन्तो महाबलाः ऋक्षवानरगोपुच्छाः क्षिप्रमेवाभिजग्निरे यस्य देवस्य यद्रूपं वेषो यश्च पराक्रमः अजायत समस्तेन तस्य सुतः पृथक् गोलाङ्गूलीषु चोत्पन्नाः केचित् सम्मतविक्रमाः ऋक्षीषु च तथा जाता वानराः किन्नरीषु च देवा महर्षिगन्धर्वाः तार्क्ष्या यक्षा यशस्विनः नागाः किंपुरुषाश्चैव सिद्धविद्याधरोरगाः बहवो जनयामासुर्दृष्टास्तत्र सहस्रशः चारणाश्च सुतान्वीरान् ससृजुर्वनचारिणः वानरान् सुमहाकायान् सर्वान् वै वनचारिणः अप्सरस्सु च मुख्यासु तथा विद्याधरेषु च नागकन्यासु च तथा गन्धर्वीणां तनूषु च कामरूपबलोपेता यथा कामं विचारिणः सिंहशार्दूलसदृशा दर्पेण च बलेन च शिलाप्रहरणाः सर्वे पादपयोधिनः नाखदंष्ट्रायुधाः सर्वे सर्वास्त्रकोविदाः विचालयेयुः शैलेन्द्रान् भेदयेयुः स्थिरान् द्रुमान् क्षोभयेयुश्च वेगेन समुद्रं सरितां पतिं धारयेयुः क्षितिं पद्ममाप्लवेयुर्महार्णवं नभस्थलं विषेयुश्च गृह्णेयुरपि तोयदान् गृह्णेयुरपि मातङ्गान् मत्तान् प्रव्रजतो वने नर्दमानाश्च नादेन पातेयुर्विहङ्गमान् ईदृशानां प्रसूतानि हरीणां कामरूपिणां शतसहस्राणि यूथपानां महात्मनां ते प्रधानेषु यूथेषु हरीणां हरियूथपाः बभोवर्यूथपश्रेष्ठा वीरांश्च जनयन् हरीन् अन्ये ऋक्षवतः प्रस्थानुपतस्तुः सहस्रशः अन्ये नानाविधान् शैलान् काननानि च भेजिरे सूर्यपुत्रं च सुग्रीवं शक्रपुत्रं च वालिनं भ्रातारूपतस्तुस्थे सर्व एव हरीश्वराः नलन्नीलं हनुमन्तमन्यांश्च हरियूथपान् ते तार्क्ष्यबलसम्पन्नाः सर्वे युद्धविशारदाः विचरन्तोर्दयन्तर्पात् सिंहव्याघ्रमहोरगान् तांश्च सर्वान् महाबाहु वाली विपुलविक्रमः जुगोपभुजवीर्येण ऋक्षगोपुच्छवानरान् तैर्यं पृथिवीशूरैः सपर्वतवनार्णव कीर्णा विविधसंस्थानैर्नानाव्यञ्जनलक्षणैः तैर्मेघबृन्दाचलकूटकल्पैर्महाबलैर्वानरयूथपालैः बभूव भूमिर्मशरीररूपैः समावृता रामसहायहेतोः इत्यार्षे श्रीमद्रामायणे वाल्मीकिये आदिकाव्ये श्रीमद्बालकाण्डे वानरसृष्टिर्नाम सप्तदशः सर्गः।